नमस्कार मित्राणि शुभसन्ध्या। कॉन्ट्राक्ट हाईस्कूल टीचर विंशति-द्वाविंशतिवर्षस्य ये संस्कृतविद्यार्थिनः सन्ति तेषां कृते सत्रमिदम् अत्यन्तं महत्त्वपूर्णमस्ति। सत्रे वयं चर्चां कुर्मः भाषाकौशलानां सम्पर्के। यत्र प्रथमं कौशलं भवति अथवा प्रारम्भिककौशलं भवति श्रवणकौशलसम्पर्के सम्प्रति अद्यद्वे वयं चर्चां कुर्मः एव। यदि एकवारं पाठ्यचर्यां पश्यामः अथवा यद् अस्माकं सिलेबस् अस्ति तत् पश्यामः चेत् तत्र कौशलानां सन्दर्भे गतवर्षे अपि अधिकाधिकाः प्रश्नाः आसन्। अतः ऐषमः अपि प्रायः सम्भवति यत् ऐषमापि परीक्षायाम् अधिकाधिकाः कौशलसन्दर्भात् प्रश्नाः भविष्यन्ति। अतः वयं सम्पूर्णध्यानेन सहित सत्रं चालयामः एव। अत्र ये खलु अवशिष्टनिमित्तमपि सिद्धतां कुर्वन्ति तेषां कृते तु कक्षा तु पूर्वमेव चलति। पुनश्च ये खलु काण्ट्राक्ट् टीचर् 23 निमित्तमपि सिद्धतां कुर्वन्ति तेषां कृते प्रथमपत्रं पुनश्च द्वितीयपत्रे संस्कृतम् एषा अपि कक्षा अपि प्रत्यहं प्रचलति। सायं 6:00 पुनश्च 10:00 एवं प्रकारेण भिन्नभिन्नसत्रद्वयं चलति। भवन्तः भागं ग्रहीतुम् अर्हन्ति एव। सम्पूर्णमुक्तरूपेण कक्षा उपलब्धा अस्ति एव। पश्यन्तु, भाषाशिक्षणाय अस्माकं 4 कौशलानि सन्ति। तत्र प्रारम्भिकसमये आगच्छति श्रवणकौशलं, द्वितीयभाषणकौशलं, तृतीयपठनकौशलं, चतुर्थलेखनकौशलं। किन्तु अद्य केवलं वयं श्रवणकौशलसम्पर्के एव चर्चां कुर्मः। यत्र श्रवणकौशलस्य आवश्यकता किमर्थम् अस्ति, श्रवणकौशलस्य विकासं कथं छात्राणां वयं कुर्मः, मूल्याङ्कनं कथं कुर्मः, एतेषु सर्वेषु विषयेषु चर्चा भविष्यति एव। भाषाशिक्षणस्य मुख्यं लक्ष्यं किम् अस्ति तदपि एकवारम् अस्माकं ज्ञातव्यमेव। अत्यन्तं महत्त्वपूर्णभागः भवति। परीक्षासु अपि प्रश्नः तस्मात् अपि भवति। भाषाशिक्षणस्य अस्माकं प्रारम्भिकं लक्ष्यमस्ति श्रवणात् प्रयोगं प्रति। अर्थात् यद् वयं शृणुमः तद् यदि वयं प्रयोगे व्यवहारं कुर्मः, प्रयोगं यदि कुर्मः, तेन अस्माकं शिक्षणं साधनं जातम् इति वक्तुं पारयामः। अर्थात् यत्किमपि भवन्तः इदानीं श्रुतवन्तः तद् यदि भवन्तः जीवने आचरन्ति तर्हि भवतः श्रवणम् अथवा शिक्षणं सार्थकतां जातम् इति वक्तुं पारयामः एव। यथा अहमपि कथं ज्ञास्यामि भवन्तः सफलतां प्राप्तवन्तः इति, मम शिक्षणमपि सम्यक् अस्ति इति अहं कथं ज्ञास्यामि, यदा भवत्सु केचन यदा परीक्षासु उत्तीर्णाः भविष्यन्ति तदा एव अहं ज्ञास्यामि यत् मम अपि शिक्षणं सार्थकता अभवत् इति। अतः श्रवणात् प्रयोगं प्रति यद् भवन्तः शृण्वन्ति यदि तत् सर्वं यदि जीवने आचरन्ति तर्हि एव शिक्षणं सफलं भवति। यदि पश्यामः चेत् अस्माकं शिक्षणकौशलं द्विविधं भवति। एकमस्ति मौखिककौशलं, द्वितीयमस्ति लिखितकौशलं। शिक्षणं कौशलं यदि पश्यामः चेत् एतद् भागद्वयम् एतस्य भवति। एकं भवति मौखिककौशलम्, अन्यमेकमस्ति लिखितकौशलं। तथैव यदि विषयान् वयं ग्रहणं कुर्मः एकस्मिन् स्थाने, अन्यस्मिन् स्थाने वयं विषयान् अभिव्यक्तिं कुर्मः। ग्रहणं कुर्मः इत्युक्ते विषयग्रहणं भवति। अत्र केवलं यत्किमपि शिक्षकः पाठयति तत्सर्वं ग्रहणं भवति। यथा इदानीम् अहं भाषाकौशलविषये वदामि, इदानीं भवन्तः सर्वे एतद् ग्रहणं कुर्वन्ति। यदि कश्चन कुत्रचित् पृच्छति तर्हि भवन्तः तत्र तद् वदिष्यन्ति चेत् तद् किं भविष्यति, अभिव्यक्त्यात्मककौशलम्। इत्युक्ते ग्रहणकौशले विषयग्रहणं भवति, अभिव्यक्तिकौशले विषयप्रकटीकरणम् एव भवति। अवगन्तुं पारयन्ति इति चिन्तयामि एव। यथा उदाहरणरूपेण एकं वदामि, काककथां श्रुतवन्तः एव। इदानीं भवन्तः ग्रहणम् अभवत्। इदानीं काककथां वदिष्यन्ति, केन वदिष्यन्ति? एकं तु लिखितद्वारा वदिष्यन्ति, अन्यथा तु मौखिकरूपेण वदिष्यन्ति काककथा। अतः अस्माकं तथैव शिक्षणमपि द्विविधं भवति। ग्रहणात्मककौशलं, वयं किमपि कथा अथवा दूरदर्शनात् कुतश्चित् श्रुत्वा एव किमपि स्मरणे स्थापयामः, अन्यथा पुस्तकादि पठित्वा अपि वयं विषयः स्मरणे स्थापयामः। अतः ग्रहणकौशलं द्विविधम् अस्ति। एकमस्ति श्रवणम्, अन्यमेकमस्ति पठनं। तथैव अभिव्यक्तिकौशलम्, अभिव्यक्त्यात्मककौशलम् अपि द्विविधं भवति। एकं भवति भाषणम्, अन्यमेकमस्ति लेखनम्। अभिव्यक्ति इत्युक्ते विषयप्रकटीकरणं। यथा इदानीम् अहं भवतः पुरस्तात् एव किमपि वदामि, तद् किमस्ति, अभिव्यक्ति एव करोमि। पूर्वम् अहं पुस्तकं पठित्वा श्रवणकौशलम् अधीतवान्,
इदानीं प्रकटीकरोमि। अत्र भवतां पुरस्तादेव अत्र स्क्रीन् मध्ये लिखितम् अस्ति किमपि, पुनश्च मम ध्वनिः अपि आगच्छति। एतत् सर्वं किम् अस्ति, अभिव्यक्तिः एव अस्ति। इदानीम् अग्रे पश्यामः, एतदासीदेव भाषाशिक्षणस्य एवं लक्ष्यम् अथवा भाषाशिक्षणसन्दर्भे सामान्यरूपेण केचन बिन्दवः आसन्। किञ्चित् ग्राफ् रूपेण अपि भवन्तः एतत् अवगन्तुम् अर्हन्ति। भाषा सामान्यरूपेण अस्ति। भाषाशिक्षणाय अस्माकं चत्वारि कौशलानि सन्ति। एकमस्ति श्रवणं, द्वितीयमस्ति भाषणं, तृतीयमस्ति पठनं, चतुर्थे अस्ति लेखनम्। अत्रापि भवन्तः द्रष्टुमर्हन्ति मौखिकरूपेण किम् अस्ति अस्माकं भाषणं पुनश्च श्रवणं। यद् भवन्तः शृण्वन्ति, अहं यानि उदाहरणानि अपि इदानीं भवतां पुरस्तात् उपस्थापयामि, तत्सर्वं भवन्तः तानि उदाहरणानि भवन्तः स्मरणे स्थापयन्ति, श्रवणं कुर्वन्ति। अतः एषा भाषा मौखिका भवति। पुनश्च अहं यत् किमपि वदामि तद् लिखितरूपेण नास्ति, अतः एतदपि मौखिकं भवति। किन्तु यत् पठामः, यथा स्क्रीन् मध्ये यत् भवतः स्क्रीन् मध्ये यत् किमपि आगच्छति, अत्र भाषाशिक्षणं मुख्यतः द्विधा, एतत् सर्वं किमस्ति, भवन्तः पठितुं पारयन्ति। अतः एषा भवति लिखितभाषा। सामान्यलिखित एवं मौखिकमध्ये एव पार्थक्यं वदामि। भवन्तः एतस्य स्क्रीन्शाट् स्वीकुर्वन्ति, तदपि लिखितं भवति। अतः भाषाशिक्षणं मुख्यतः द्विधा भवति, एकः अस्ति लिखितम्, अन्यमेकम् अस्ति मौखिकमेव। लिखितभाषारूपेण समागच्छति पठनं पुनश्च लेखनम्, अन्ते मौखिकभाषारूपेण आगच्छन्ति श्रवणं भाषणं च। इदानीं प्रारम्भिककौशलमेव अस्ति अस्माकं श्रवणकौशलम्। अतः श्रवणकौशलसम्पर्के वयम् इदानीं चर्चां कुर्मः एव। किं नाम श्रवणं? नाम कर्णाभ्यां ध्वनिग्रहणं श्रवणम् इति उच्यते। किं नाम श्रवणम् इत्युक्ते? श्रवणम् इत्युक्ते किं? कर्णाभ्यां, कर्णद्वयम् अस्माकं वर्तते, तेन यद् ध्वनिं वयं शृणुमः तदेव श्रवणं भवति। इदानीम् अहं मम पाठनकाले अत्र एकं यानं गच्छति, स हॉर्न् ददाति, शब्दं भवति, अतः अहं तत् श्रुत्वा तत्र पश्यामि, अतः तदेव श्रवणम् अभवत्। इदानीं भवन्तः मम वीडियो पश्यन् तस्मिन् काले कश्चन भवतम् आहूयति एव, तदपि किं भवति? श्रवणं भवति। भवती यत् मम ध्वनिं शृण्वन्ति तदपि श्रवणमेव अस्ति। अतः कर्णाभ्यां ध्वनिग्रहणं श्रवणम् इति उच्यते एव। श्रवणकौशलं भाषायाः प्राथमिककौशलं भवति। यदि भवन्तः भाषाशिक्षणं कारयन्ति, तस्मिन् भाषाशिक्षणे प्रथमं कौशलम् अस्माकं भवति श्रवणकौशलम्, अथवा प्राथमिकं कौशलं भवति श्रवणकौशलमेव। अनन्तरमेव आगच्छन्ति भाषणं, पठनं, लेखनं। यदि भाषां भवन्तः ऊर्ध्वगतिं नेतुम् इच्छन्ति, कश्चन बालः सम्यक् रूपेण यदि भाषां वक्तुं कदाचित् समर्थः भवति, तस्य कारणं भवति चतुर्णां कौशलानां सम्यक् रूपेण प्रयोगः एव। एकम् उदाहरणम् अत्र भवतां पुरस्तात् एव दर्शयामि। अत्र कथम् एव भाषाशिक्षणे ऊर्ध्वगतिं प्राप्तं भवति। यदि छात्रान् वयं प्रारम्भिकसमये श्रवणं कौशलस्य विकासं कुर्मः, तदुपरान्तं भाषणकौशलस्य, तृतीये पठनकौशलस्य, चतुर्थे लेखनकौशलस्य विकासं कुर्मः चेत् छात्राणां भाषाज्ञानवृद्धिः भवति, ऊर्ध्वगतिमपि ते प्राप्नुवन्ति, यथा मातृभाषा। द्वितीय अस्ति, पश्यन्तु अधोगतिः कदा आगच्छति। यथा वयम् आङ्ग्लभाषां कथं पठामः, प्रारम्भिकसमये वयं वर्णानां ज्ञानं पठामः, ए तदुपरान्तं बि, एवं प्रकारेण वर्णानां ज्ञानं प्रारम्भिकसमये अस्माकं भवति। गृहे आङ्ग्लभाषायाः व्यवहारः नास्ति, दूरदर्शनेषु अपि आङ्ग्लभाषायाः व्यवहारः नास्ति, अतः न तु श्रवणं भवति न तु भाषणं भवति, पठनम् अपि न भवति। प्रारम्भिकसमये लेखनकार्यस्य प्रारम्भं भवति। अतः किं भवति, इदानीं प्रथमकक्षातः एव अस्माकम् उत्कलप्रदेशे केवलं नास्ति, सम्पूर्णभारते प्रथमकक्षातः एव संस्कृतम् अस्ति। तथापि 12 वर्षाणि पठनात् परमपि छात्राः आङ्ग्लभाषया एकं वाक्यमपि वक्तुं समर्थाः न भवन्ति एव। प्रथमकक्षातः एव अस्ति आङ्ग्लभाषा, किन्तु 12 वर्षाणि पठनात् परमपि ते वक्तुं न पारयन्ति। कारणं तत्र अधोगतिगमनस्य कारणमस्ति। प्रारम्भिकसमये ते आङ्ग्लभाषाद्वारा लेखनकार्यस्य प्रारम्भं भवति। अस्तु, इदानीं वयं श्रवणकौशलविषये पश्यामः। श्रवणकौशलम् अस्माकं प्रारम्भिककौशलं भवति। मातृभाषया किं भवति, अस्माकं प्रारम्भिकसमये गृहे जनाः मातृभाषया वार्तालापं कुर्वन्ति, दूरदर्शनेषु अपि मातृभाषा आगच्छति, मित्रैः साकमपि अस्माकं मातृभाषा एव व्यवहारं भवति। अतः मातृभाषया भाषणं भवति, तेन एव वयं वदामः, अनन्तरं पुस्तकानि पठामः, अन्ते लिखामः चेत् तद् आजीवनम् अस्माकं स्मरणे भवति एव। अग्रे गच्छामः।
श्रवणात् परम अर्थ अवबोधात्मिका शक्ति जायते। श्रवणात् परं किं भवति? अर्थ अवबोधात्मिका शक्ति जायते। एतद् शब्दपठनकाले अहं किञ्चित् हडबड अभवमेव। श्रवणात् परं यत्किमपि अहं वदामि तत्सर्वं भवन्तः शृण्वन्ति एव। तत् परं भवन्तः किं कुर्वन्ति? तस्य अर्थं ज्ञातुम् इच्छन्ति। एतस्य अर्थं किं भवति, एतस्य अर्थं किं न भवति। अत्र एकः शब्दः लिखितमस्ति, अर्थ अवबोधात्मिका शक्ति। एतस्य शब्दस्य अर्थं किम् अस्ति? एतत् भवन्तः सर्वे चिन्तयन्ति एव। अर्थात् किमपि शब्दं शृण्वन्ति, शब्दस्य श्रवणात् परं तस्य अर्थं यदि भवन्तः जानन्ति चेत् किम् अभवत्? भवतः श्रवणं सार्थकं जातम्। अथ उदाहरणरूपेण एकं वदामि, डिम्बः। इदानीं डिम्बः इति शब्दं श्रुत्वा जनाः भिन्नं भिन्नं चिन्तयन्ति। डिम्बः इत्युक्ते किं? डिम्बः इत्युक्ते भवति शिशुः इति वदामि चेत् भवतः श्रवणम् इदानीं सार्थकं जातमेव। अर्थ अवबोधस्य बाधकः श्रोता वक्ता च। यदि कुत्रचित् भाषणं चलति, तस्मिन् स्थाने वक्तारः यदि सम्यक् रूपेण न शृण्वन्ति तर्हि अर्थ अवबोधे किं भवति? बाधकं भवति, बाधा भवति। अस्माकं शिक्षकः कक्षासु पाठयति एव। शिक्षकस्य पाठनकाले केचन छात्राः शिक्षकस्य पाठम् अवगच्छन्ति, केचन न अवगच्छन्ति। ये न अवगच्छन्ति तेषां कारणं किं? ते अन्यमनस्काः भवन्ति। शिक्षकस्य पाठनकाले अन्यस्मिन् स्थाने विषये चिन्तयन्ति। अतः किं भवति? अर्थ अवबोधे बाधा भवति। कदाचित् शिक्षकस्य अपि दोषः भवति, शिक्षकः अपि सम्यक् रूपेण न पाठयति, अतः छात्राणाम् अपि अवबोधः न भवति। अतः अर्थ अवबोधस्य बाधकः यदि कश्चन भवति तर्हि तत्र श्रोता तस्य उत्तरदायी भवति, वक्ता अपि भवति एव। श्रवणकार्यं प्रदूषणेन अध्यापनं मूल्याङ्कनं च न्यूनं भवति। यदि अस्माकं श्रवणं कार्यं किं भवति? प्रदूषणं भवति। प्रदूषणम् इत्युक्ते सम्यक् रूपेण न चलति। सम्यक् रूपेण यदि वयं न शृणुमः तेन किं भवति? अस्माकम् अध्यापनमपि नष्टं भवति। यथा अहं पाठयामि एकस्मिन् स्थाने, यत्र अहम् इदानीम् उपविश्य पाठयामि तस्मिन् स्थाने बहूनि यानानि गच्छन्ति एव। तेन एव मार्गेण बहूनि यानानि गच्छन्ति। तत्र के शब्दः भवति। इदानीं तदपि भवन्तः यदि शृण्वन्ति चेत् भवतामपि अर्थ अवबोधः न भवति। अतः श्रवणकार्यं यदि प्रदूषणं भवति चेत् अध्यापनम् अर्थात् शिक्षणं नष्टं भवति, पुनश्च छात्राणां मूल्याङ्कनमपि वयं कर्तुं कदापि न पारयामः एव। अतः एतदासीत् एव श्रवणकौशलस्य लक्ष्यं किम् आसीत्। अतः भवन्तः एतत् सम्पूर्णरूपेण स्मरणे स्थापयन्तु श्रवणकौशलस्य महत्त्वविषये। यतोहि यदि भवन्तः पायिण्ट् इत्यादिकं यदि स्मरणे स्थापयन्ति चेत् प्रश्नः यदि डिफ्रेण्ट् रूपेण अपि पृच्छति चेत् अपि समस्या नास्ति। श्रवणकौशलस्य विकासस्य किं किम् अस्माकं लक्ष्यानि सन्ति तस्मिन् विषये एकवारं चर्चां कुर्मः एव। अस्माकं लक्ष्यं किं किम् अस्ति? श्रवणकौशलस्य विकासं वयं किमर्थं कर्तुम् इच्छामः? श्रवणकौशलस्य विकासाय कानिचन साधनानि सन्ति। लघुबालाः सन्ति एव, लघुबालानां तु एव तथा श्रवणकौशलस्य विकासम् अनुक्षणं न भवति। तदर्थम् अस्माकं प्रयासः करणीयः। अतः कथं लघुबालानां शिशूनां श्रवणकौशलस्य विकासः भविष्यति तस्मिन् विषये इदानीं चर्चयामः। गुरुमुखात्। गुरु इत्युक्ते पिता माता परिवारजनाः सर्वे तत्र भवन्ति एव। गुरूणां सम्मुखात् अथवा गुरूणां मुखात् या वाणी आगच्छति तां वाणीं श्रुत्वा अपि छात्रस्य वा शिशूनां श्रवणकौशलस्य अपि विकासः भवति। यतोहि गुरु सम्यक् रूपेण उच्चारणं करोति शब्दानाम्, अतः तस्य तेन अपि विकासः भवति। द्वितीयबिन्दुः अस्ति परिवारसदस्याः। ये खलु अस्माकं परिवारसदस्याः सन्ति तेषाम् अपि मुखात् यदि सः वाणीं शृणोति, परिवारे अपि यदि किं नाम मातृभाषया भवतु अथवा संस्कृतभाषया भवतु, यदि ते वार्तालापं कुर्वन्ति तेन अपि तस्य श्रवणकौशलस्य अपि विकासः भवति। यथा ते गृहे वार्तालापं कुर्वन्ति, यादृशानां शब्दानां प्रयोगं कुर्वन्ति, परवर्तिकाले अपि सः बालः अपि तथैव व्यवहरति एव। आकाशवाणीतः अपि वयं शब्दान् श्रुत्वा अपि अस्माकं श्रवणकौशलस्य विकासं कर्तुं पारयामः। परवर्तिबिन्दुः अस्ति दूरवाणीद्वारा अपि वयं यूट्यूब् द्वारा अपि अस्माकं श्रवणकौशलस्य विकासं कर्तुं पारयामः। ध्वनिमुद्रकयन्त्रं, ध्वनिविस्तारकयन्त्रम् एतानि अपि सन्ति येन वयम् अस्माकं श्रवणकौशलस्य विकासं कर्तुं पारयामः। श्रवणकौशलस्य विकासद्वारा अस्माकं किं किं भवति नाम उच्चारणशुद्धता आगच्छति।
यदि सम्यक् रूपेण यदि वयं शृणुमः तेन अस्माकं किं भवति उच्चारणशुद्धता आगच्छति। यथा ह्रस्वः दीर्घः प्लुतः एतेषां शब्दानामपि सम्यक् रूपेण उच्चारणं भवति। यथा उदाहरणरूपेण अत्र एकम् अहं वाक्यं वदामि। प्रायतः उत्कले सर्वत्र मूर्ख इति वदन्ति एव। मूर्ख इति कथने किम् अशुद्धं भवति, तत्र किं भवति मू दीर्घौ अस्ति वा मध्ये, अतः मूर्खः एवं तत्र उच्चारणं भवति। अतः ह्रस्ववर्णस्य उच्चारणं कुत्र करणीयं, दीर्घवर्णस्य उच्चारणं कथं करणीयं, प्लुतवर्णस्य उच्चारणं कथं करणीयम्, एतेषु विषयेषु अस्माकं ध्यानं दातव्यं। यतो श्रवणात् परं यदि सम्यक् रूपेण वयं शृणुमः चेत् अनन्तरमेव तस्य प्रयोगः अपि वयं सम्यक् रूपेण कुर्मः एव। अनन्तरं भाषणकौशलस्य सम्यक् रूपेण अभिवर्धनं भविष्यति एव। अल्पप्राणमहाप्राणवर्णयोः प्रभेदः यत् ये खलु अल्पप्राणवर्णाः सन्ति पुनश्च ये महाप्राणवर्णाः सन्ति तयोः अपि सम्यक् रूपेण प्रभेदः अपि ज्ञापनीयः। क इति अल्पप्राणः अस्ति, ख इदानीं महाप्राणः भवति। पुनश्च स त्रयं भवति, तालव्यस दन्त्यस मूर्धन्यस, एतेषाम् अपि समुचितरूपेण उच्चारणमपि कारणीयम्। महर्षिजैमिनेः एकवाक्यं, महर्षिजैमिनेः मीमांसादर्शने एकं वाक्यमपि प्रसिद्धम् अस्ति। स्तोत्रग्रहणे हि लोके प्रसिद्धः। सम्पूर्ण संसार यदि वयं पश्यामः चेत् अत्र शब्दस्य, एकस्य शब्दस्य ग्रहणमपि जीवनसार्थकं भवति एव। यदि श्रवणकौशलम् एकवारं वयं पश्यामः चेत् श्रवणकौशलम् अस्माकं द्विविधं भवति। एकमस्ति सामान्यश्रवणम्, अन्यम् एकमस्ति चयनात्मकश्रवणम् एव। ध्यानेन स्थापयन्तु एव, श्रवणकौशलं कतिविधम् इति कदाचित् प्रश्नं भवितुम् अर्हति। श्रवणकौशलम् अस्माकं द्विविधं भवति, सामान्यश्रवणम्, अन्यम् एकमस्ति चयनात्मकश्रवणं। किं नाम सामान्यश्रवणं तदपि एकवारं भवन्तः पश्यन्तु। किं नाम सामान्यश्रवणं? कक्षायां स्वल्पस्मरणशक्तिसम्पन्नछात्रः शिक्षकस्य मुखनिःसृतं वाणीं वारं वारं श्रुत्वा सम्यक् ज्ञानं प्राप्नोति। उदाहरणरूपेण अहं मम उदाहरणमेव अत्र उपस्थापयामि। यदा अहं प्रारम्भिकसमये मम सम्भाषणवर्गे आसं तस्मिन् काले अहं शिक्षकः यदा बौद्धिकं ददाति तस्मिन् काले एव तस्य मुखं दृष्ट्वा एव स यथा वदति तथैव अहम् अभ्यासं कृतवान्, येन इदानीं मम सम्भाषणमपि सम्यक् रूपेण जायते एव। अतः अत्र किं उल्लिखितः अस्ति, शिक्षकस्य मुखनिःसृतवाणीं कश्चन छात्रः यदि वारं वारं शृणोति तेन अपि तस्य किं भवति नाम किमपि ज्ञानस्य वृद्धिः भवति। इतोपि एकम् उदाहरणं वदामि। अहं यदा 10वीं कक्षायाम् आसं तस्मिन् काले अस्माकं यः विज्ञानशिक्षकः आसीत् सः बोर्ड् परीक्षायाः पूर्वं वारं वारं समागत्य एव सोलार् सेल् विषये पाठितवान्। अहं तु मूर्खवत् एव आसम्, अतः तद् सः विषयः मम स्मरणे आसीत्। अनन्तरं परीक्षायाम् अपि समानरूपेण एव प्रश्नः आसीत्, अहम् उत्तम अङ्कान् अपि आनीतवान् परवर्तिकाले। अतः यदि कश्चन दुर्बलः छात्रः अस्ति, शिक्षकस्य वाणीं वारं वारं शृणोति चेत् तस्यापि ज्ञानवर्धनं भवति। एतद् पञ्चविधं भवति सामान्यश्रवणं, पञ्चविधं वर्तते। ते के च वर्तन्ते? प्रारम्भिकसमये अस्ति पर्याप्तश्रवणं, प्रारम्भे एव आगच्छति पर्याप्तश्रवणम्, एकमेकम् अंशं टिक् कुर्मः एव। तदुपरान्त आगच्छति शान्तचित्तश्रवणम्, एकाग्रश्रवणम्, अनौपचारिकश्रवणं, बाधाहीनश्रवणं। पञ्चश्रवणकौशलविषये अपि चर्चां कुर्मः। सामान्यश्रवणं पञ्चभागेषु विभक्तः, एतेषां विषये अपि चर्चां कुर्मः एव। प्रारम्भिकसमये अस्ति पर्याप्तश्रवणं। भवन्तः एतस्मिन् PDF विषये मा चिन्तयन्तु। PDF भवन्तः कृते अहं टेलिग्राम् मध्ये एव प्रेषयिष्यामि, स्वतन्त्र वाट्सप् ग्रूप् अस्ति तत्रापि प्रेषयिष्यामि। अतः PDF विषये मा चिन्तयतु, स्क्रीन्शाट् इत्यादिकं न स्वीकुर्वन्तु, PDF भवन्तः निश्चयेन प्राप्स्यन्ति एव। प्रारम्भिकसमये अस्ति सामान्यश्रवणस्य प्रथमांशः पर्याप्तश्रवणं। किं नाम पर्याप्तश्रवणम्? एकं विषयं वारं वारं श्रवणमेव पर्याप्तं। पर्याप्तमिति कदा वदामः? यदा कुत्रचित् वयं भोजनाय गच्छामः, सः अधिकाधिकं वारद्वयं वारत्रयं यदि परिवेशयति तदा वयं वदामः पर्याप्तम्, आवश्यकता नास्ति। पर्याप्तं नाम एकं विषयं यदि वयं वारं वारं शृणुमः तदेव भवति पर्याप्तश्रवणम् इति। यथा गतवर्षे ये OSSTD परीक्षासमये आसन् ते प्रारम्भिकसमये तद् मम विषयं दृष्टवन्तः, पुनश्च CHT समये अपि दृष्टवन्तः, ऐषमपि OSSTD समये दृष्टवन्तः, इदानीं पुनश्च पश्यन्ति। तेषां कृते एतद् भवति पर्याप्तश्रवणम् इति। वारं वारं ये खलु मम वीडियो पश्यन्ति तेषां कृते पर्याप्तश्रवणम् एतदेव भवति। शान्तचित्तश्रवणं
साहित्यिकरूपेण पश्यन्ति चेत् स्वयमेव ज्ञातुं पारयन्ति। यदि वयं स्थिरमनसि यदि उपविशामः, एकं विषयं यदि चिन्तयामः, तदेव भवति शान्तचित्तश्रवणं। मनं यदि शान्तं कुर्मः चेत् मनः भवति। इदानीं शान्तमनेन यद् वयं शृणुमः तदेव अस्ति शान्तचित्तश्रवणम् इति। छात्रः स्थिरमनसि यदि एकं विषयं पठति वा शृणोति तर्हि अवबोध्यविषयः अपि बोधगम्यः भवति। अवबोध्य इत्युक्ते न बोध्यविषयः, अबोध्यविषयः, अत्र अवबोध इति अवबोध्य अभवत्, न अबोध्यविषयः इति भवति। अबोध्यविषयः अपि बोधगम्यः भवति। अर्थात् यदि शान्तचित्तेन यदि वयम् उपविश्य पठामः चेत् अपि, यथा अहं पाठयामि, कदाचित् मम पठनं भवतां कृते रुचिकरं न भवति, किन्तु यदि कदाचित् भवन्तः शान्तचित्तेन यदि वसन्ति चेत् अबोध्यविषयः, अर्थात् यत् सरलं संस्कृतं वदामि तदपि भवतः कृते कदाचित् अत्यन्तसरलं भविष्यति एव। अग्रे अस्ति एकाग्रश्रवणं। शिक्षकम् अभितः उपविश्य इन्द्रियान् एकीकृत्य यत् श्रवणं भवति तदेव अस्ति एकाग्रश्रवणं। शिक्षकः पाठयति, तस्मिन् काले पुस्तकम् इत्यादिकं नास्ति, वयम् एकाग्रचित्तेन एव, तर्हि एकाग्रचित्तेन इत्युक्ते शिक्षकः पाठयति, वयं शिक्षकाणां पुरतः उपविश्य एकाग्रचित्तेन यदि शृणुमः चेत् तदेव भवति एकाग्रश्रवणम् इति। इत्युक्ते सामान्यरूपेण साहित्यिकशब्देन अपि भवन्तः पश्यन्ति चेत् अपि अर्थम् अवगन्तुं शक्नुवन्ति एव, अत्र संशयः नास्ति एव। शिक्षकम् अभितः उपविश्य अथवा शिक्षकं भवतु, परिवारसदस्याः भवन्तु, येषां पुरतः अपि चित्तेन यदि उपविश्य यदि शृण्वन्ति चेत् तदेव भवति एकाग्रश्रवणमेव। परवर्ती समये अस्ति सामान्यश्रवणस्य चतुर्थ अंशः अनौपचारिकश्रवणं। विषयवस्तु बहिर्भूत किन्तु पाठ्यसम्बन्धी। यथा अहम् उदाहरणानि यत्र भवतां पुरस्तात् स्थापयामि, उदाहरणानि तु वक्तुं न पारयामः। यथा CHD निमित्तम् अहं कदाचित् जनरल् नालेज् पाठयामि, तत्र ओलम्पिक् विषये पाठयामि। कदाचित् ओलम्पिक् विषयः CHD जनरल् नालेज् मध्ये न आगमिष्यति, तथापि भवन्तः तद् विषयं पश्यन्ति एव, तदेव अस्ति अनौपचारिकं श्रवणम्। अनौपचारिकं श्रवणम् इत्युक्ते विषयबहिर्भूत किन्तु पाठ्यसम्पर्कः वर्तते एव। परवर्ती शब्द बिन्दुः अस्ति सामान्यश्रवणस्य पञ्चमांशः बाधाहीनश्रवणं। बाधाहीन इत्युक्ते शब्दप्रदूषणस्थाने उपविश्य पठनं वा श्रवणं। यदि यत्र किमपि शब्दः न भवति, निःशब्दः अस्ति, निष्पदः अस्ति, कुत्र तस्य कस्यचित् पदम् अपि तत्र न पतति, कस्यचित् शब्दमपि न आगच्छति, तस्मिन् स्थाने उपविश्य यदा भवन्तः पठन्ति वा किमपि शृण्वन्ति अथवा कश्चन पठति तस्य वाणीं यदि भवन्तः शृण्वन्ति तदेव भवति बाधाहीनश्रवणम्। एतदेव आसीत् एव सामान्यश्रवणस्य पञ्च अंशाः। यत्र खलु आसीत् पर्याप्तश्रवणं, शान्तचित्तश्रवणम्, एकाग्रश्रवणं, पुनश्च अनौपचारिकश्रवणं, बाधाहीनश्रवणम्। इदानीम् एकवारं वयं पश्यामः चयनात्मकश्रवणविषये एव। श्रवणं द्विविधं भवति, सामान्यश्रवणं पुनश्च चयनात्मकश्रवणम्। इदानीं चयनात्मकश्रवणविषये पश्यामः। पठनकाले शिक्षकमुखनिःसृत कांश्चन अंशान् छात्राः ग्रहणं कुर्वन्ति। यथा उदाहरणकथाः। यथा उदाहरणरूपेण अहं वदामि, मम कथनकाले एकं द्वयम् उदाहरणमपि वदामि, मम जीवनतः अपि वदामि। तस्मिन् समये किं कुर्वन्ति भवन्तः, मम ये केचन मित्राणि सन्ति, ते मां व्यक्तिगतदूरभाषसङ्ख्यां प्रति अपि सन्देशं प्रेषयन्ति, भवतः जीवने एवम् अभवत् वा इति। अतः यद्यपि सः विषयः न तु पाठ्यसम्बद्धः आसीत्, न तु विषयसम्पर्कीयः आसीत्, तथापि तम् अंशं भवन्तः स्वीकृतवन्तः। यथा पूर्वम् अहम् उक्तवान् एव, अहं मम विद्यालयस्य विषये एव यथा सोलार् सेल् विषये शिक्षकः पाठितवान्, एकम् उदाहरणमासीत्, कदाचित् तद् सर्वमपि भवन्तः श्रुतवन्तः। तदेव अस्ति चयनात्मकश्रवणं। न तु विषयवस्तु भवति, न तु पाठ्यसम्पर्कीयः भवति। ते अंशाः अपि परीक्षा उपयोगिनः न भवन्ति, किन्तु अनेन छात्राणां साधारणज्ञानस्य बुद्धिः भवति। इतोपि किं भवति, कदाचित् ते अंशाः अपि परीक्षासु अपि न आगच्छति। यथा अहं मम जीवने मम विज्ञानशिक्षकः मां किं पाठितवान्, पर्याप्तश्रवणम् उदाहरणरूपेण मुक्तवान् एव। सः प्रश्नः तु कदापि परीक्षासु न भविष्यति, तथापि तद् भवन्तः स्वीकृतवन्तः। अतः तदेव अस्ति चयनात्मकश्रवणम्। इतोपि तत्र उल्लिखितः अस्ति, किन्तु अनेन किं भवति, सामान्यज्ञानस्य वृद्धिः भवति। एतदपि पञ्चभागेषु विभक्तः अस्ति। समस्यामूलकः, नूतनशब्दग्रहणं, संरचनात्मकपदः, व्याकरणरूपः, सन्दर्भवाक्यं।
पश्यामः एकवारम् एकस्मिन् विषये किञ्चित् विस्तृतरूपेण एव चर्चां कुर्मः एव। पुनश्च इतोपि परीक्षा उपयोगिनः ये प्रश्नाः सन्ति तान् अपि एकवारं चर्चासु अपि स्थापयामः। प्रारम्भिकसमये अस्ति समस्यामूलकं। केचन अंशाः छात्राणां कृते अत्यन्तं कष्टसाध्यं समस्यामूलकं भवति। एतादृशान् विषयं पाठनकाले छात्रे मनयोगपूर्वकं शृणोति। यथा उदाहरणरूपेण यदि अहम् अत्र यदि शब्दरूपं पाठयामि चेत् भवन्तः कदाचित् न श्रोतुम् इच्छन्ति। किमर्थं? शब्दरूपं भवतः स्मरणे अस्ति एव। किन्तु इदानीं भवन्तः यदि पेडागुजि अस्ति इदानीम् एतदपि सत्रमपि केचन न पश्यन्ति। तस्य कारणं ते जानन्ति इति चिन्तयन्ति, किन्तु यदा भाषामनोविज्ञानं पाठयामि तदा बहुजनाः पश्यन्ति। तस्य कारणं किम् अस्ति? अबोध्यविषयः कष्टविषयः भवति, किन्तु मनश्शान्तं कृत्य यदि शृणोति चेत् कष्टविषयः अपि सरलं भवति। अतः तदेव अस्ति समस्यामूलकं विषयं सामान्यचित्तेन यदि शृणुमः चेत् बहु लाभः भवति। नूतनशब्दग्रहणं परवर्ती अस्ति। नूतनशब्दग्रहणम् अहं मम उदाहरणम् एकं पर्याप्तश्रवणस्य पाठनकाले एकं कथाम् उक्तवान्। तस्मिन् समये एकं द्वयं नूतनशब्दमपि उक्तवान्। तदेव अस्ति नूतनशब्दग्रहणं। चयनात्मकश्रवणे शिक्षकस्य पाठनकाले वयं किं कुर्मः? एकं द्वयं शब्दमपि अस्माकं स्मरणे स्थापयामः। यथा एकम् उदाहरणम् अत्रापि वदामि। 2019 तमवर्षे एव 18 अन्ते एव संस्कृतभारतीपक्षतः भ्रान्तसम्मेलनम् आसीत्। तत्र मुख्यवक्तुः भाषणकाले स उक्तवान् एव, ते उक्तवन्तः एव अद्य द्वे इति। तदा अद्य द्वे इति शब्दस्य अर्थम् अहं न जानामि। तस्य भाषणं सम्पूर्णमपि मम स्मरणे न आसीत्, तथापि अद्य द्वे इति शब्दः मम स्मरणे अभवत्। अतः नूतनशब्दस्य किं भवति? ये कठिनशब्दाः भवन्ति, यदि वयं चयनात्मकश्रवणे किं भवति? तान् कठिनशब्दान् अपि वयं केवलं स्वीकुर्मः एव। संरचनात्मकपदं प्रारम्भिकसमये किं भवति? कठिनशब्दानाम् अर्थं छात्राः न जानन्ति, किन्तु आवश्यकसमये वाक्यव्यवहारं ज्ञात्वा तादृशं पदम् अपि रचयति। अर्थात् प्रारम्भिकसमये यथा अहम् उक्तवान् अद्य द्वे इति पदं, कदाचित् अद्य द्वे इति पदस्य अर्थमपि न ज्ञातवान् अहं, किन्तु परवर्ती समये यदा अद्य द्वे इति शब्दं ज्ञातवान् तस्य संरचनाम् इत्युक्ते रचनां कृतवान्। अद्य द्वे वृष्टिः न भवति, अथवा अद्य द्वे भोजनं सम्यक् आसीत्। एवं प्रकारेण वाक्यानां रचनां कृत्वा अपि वयं तस्य अपि अर्थमपि जानीमः, स्वस्य रचनाकौशलस्य अपि विकासं कुर्मः एव। कदाचित् रचनाद्वारा अपि सृजनात्मककौशलद्वारा अपि भाषाविकासः भवति एव। व्याकरणरूपः प्रारम्भिकसमये व्याकरणविषये ध्यानं न ददाति छात्रः, किन्तु शिक्षकम् अनुकृत्य रामशब्दवत् अन्यशब्दानां प्रयोगविषये अपि जानाति एव। प्रारम्भिकसमये किं भवति? व्याकरणविषये वयं न ध्यानं दद्मः। अहं गच्छति, वयं खादामि, एवमपि वयं वदामः। किन्तु यदा शिक्षकः वदति यथा रामशब्दः भवति तथैव अन्यशब्दाः अपि भवन्ति। एवं शिक्षकस्य मुखात् एवं वाणीं श्रुत्वा वयमपि किं कुर्मः? व्याकरणविषये अपि किञ्चित् ध्यानमपि दद्मः एव। परवर्ती बिन्दुः अस्ति सन्दर्भवाक्यं। विषयस्य आलोचनासमये शिक्षकः श्लोकान् सुभाषितानि श्रावयति। तान् श्रुत्वा छात्रः स्वजीवने अपि आचरति। किं भवति? पश्यामः केषुचित् स्थानेषु केचन छात्राः भवन्ति। शिक्षकः कक्षासु किं करोति? मातृभाषाकक्षां पश्यन्तु। इदानीं मातृभाषामध्ये यद् रूढिः भवति अथवा लोकवाणी भवति तत्तु लघुबालाः कदापि न पठन्ति, किन्तु शिक्षकस्य कथनकाले एतत् सर्वं ते श्रुत्वा तेषां स्मरणे एव भवति। अनन्तरम् एतेषां प्रयोगः अपि ते कक्षासु अपि कुर्वन्ति अथवा स्वजीवने अपि कुर्वन्ति। एतदेव आसीत् अस्माकं चयनात्मकश्रवणस्य 5 अंशाः। ये भवन्ति खलु समस्यामूलकं, नूतनशब्दग्रहणं, संरचनात्मकपद, व्याकरणरूपः, सन्दर्भगतवाक्यं। नाम स्तरत्रयम् अस्माकं भवति। प्राथमिकस्तर, माध्यमिकस्तर, उच्चस्तर। उच्चस्तरे श्रवणकौशलस्य विकासस्य तथा आवश्यकता न भवति यावत् अस्माकं प्राथमिक पुनश्च माध्यमिकस्तरे आवश्यकता भवति। अतः प्राथमिक पुनश्च माध्यमिकस्तरे छात्राणां बालानां कथं वयं श्रवणकौशलस्य विकासं कुर्मः तस्मिन् विषये एकवारं चर्चां कुर्मः एव। प्राथमिकस्तरे छात्राः किम् इच्छन्ति? पठितुं ते न इच्छन्ति, ते केवलं गीतं, नृत्यम् इत्यादि इच्छन्ति। अतः
प्राथमिकस्तरे वयं शिशुगीतानि, अभिनयगीतानि, हास्यवीरकथा च अस्माकं श्रावणीयम्। अर्थात् शिशुगीतानि, संस्कृतस्य शिशुगीतं किं नाम चटक चटक रे चटक, एतद् गीतं भवितुम् अर्हति। अभिनयगीतम् इत्युक्ते एकः शृगालः, एतत् शृगालगीतम् अपि भवितुम् अर्हति। अनेन छात्राः अभिनयं कुर्वन्ति, तेषां शब्दज्ञानं भवति। पुनश्च हास्यवीरकथाश्च, याः कथाः सन्ति, पञ्चतन्त्रतः कथा भवतु, एताः कथा अपि तेषां कृते अपि वक्तव्या। द्वितीय अस्ति माध्यमिकस्तरे, समान एव अस्ति। प्राथमिक इत्युक्ते आगच्छति अस्माकं कक्षा प्रथमीतः पञ्चमी पर्यन्तं, माध्यमिकम् इत्युक्ते भवति कक्षा षष्ठीतः अष्टमी पर्यन्तं। माध्यमिकस्तरे अस्माकं किं करणीयं, तस्मिन् स्थाने शिक्षकः करुणवीरहास्य रत उपेताः कथाः श्रावयितुं शक्नोति। उद्देश्यं किम् अस्ति अस्माकं, छात्रः यथा सरलं शुद्धं च संस्कृतं वक्तुं समर्थः भवेयुः, पुनश्च सरले शुद्धे संस्कृते च स्वमनोभावं प्रकटयितुं यथा समर्थः भवेयुः। एतदेव अस्माकं श्रवणकौशलस्य विकासस्य अस्माकं मुख्यं लक्ष्यम् उद्देश्यं भवति। श्रवणकौशलद्वारा अस्माकं छात्रस्य कुत्र कुत्र लाभः भवति इत्युक्ते छात्राणां मानसिकविकासः भवति। ये छात्राः भवन्ति तेषां मानसिकविकासः भवति। पुनश्च ते नूतनान् शब्दान् पुनश्च तेषाम् अर्थान् अपि ते जानन्ति। अनेन किं भवति, तेषां शब्दकोशस्य बुद्धिः भवति। प्रश्नः कदाचित् भवितुम् अर्हति, छात्राणां शब्दकोशस्य बुद्धिः कथं भवति नाम, ते समुचितरूपेण वाक्यानि श्रुत्वा तेषां मानसिकविकासः भवति। अनेन नूतनशब्दान् तेषाम् अर्थान् च अपि ते ज्ञातुम् इच्छुकाः भवन्ति। शिक्षां प्रति तेषाम् आग्रहः वर्धते। यथा पश्यन्तु, केचन छात्राः कक्षासु किं भवन्ति, गणितं पठितुम् इच्छन्ति, केचन मातृभाषां पठितुम् इच्छन्ति, केचन विज्ञानं पठितुम् इच्छन्ति। तस्य कारणं किं, केचन इङ्ग्राजि अपि पठितुम् इच्छन्ति। तस्य कारणं भवति सा मातृभाषा वा सा भाषा किं पूर्वमेव तेषां स्मरणे तथैव अस्ति। अतः ते छात्राः तदेव विषयं पठितुम् अधिकाधिक इच्छुकाः भवन्ति। पुनश्च तेषाम् उच्चारणे अपि शुद्धता स्वयम् आगच्छति। परवर्तिकाले श्रवणकौशलस्य विकासात् परं ते वादविवादेन स्वस्य विचारान् तर्कद्वारा अपि प्रकटयितुं ते समर्थाः भवन्ति। अतः एतत् सर्वमेव अस्माकं श्रवणकौशलस्य लक्ष्यं भवति। आशा करोमि भवन्तः एतत् सम्पूर्णरूपेण चर्चासत्रे भागं गृहीतवन्तः इति। इदानीं वयं पश्यामः, प्रश्नोत्तराणां विषये चर्चां कुर्मः। एते प्रश्नाः अपि पूर्वमपि अस्माकं परीक्षासु अपि आसन् एव OSSTT मध्ये। सामान्यश्रवणस्य विभागे अन्तर्भुक्तम्, एतेषु कः सामान्यश्रवणस्य विभागे अन्तर्भुक्तः अस्ति। एकाग्रश्रवणं, सन्दर्भवाक्यश्रवणं, समस्यामूलकं श्रवणं, व्याकरणरूपश्रवणं। सामान्यश्रवणं के सन्ति, पर्याप्तश्रवणं, शान्तचित्तश्रवणं, एकाग्रश्रवणं, अनौपचारिकश्रवणं, बाधाहीनश्रवणम्। एते पञ्च एव भवन्ति सामान्यश्रवणस्य अन्तर्भुक्तः। अतः एतेषु कः भवति, एकाग्रश्रवणमेव भवति। समुचित उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति। अत्र उत्तराणि अपि लिखन्तु। कदाचित् अहं चिन्तयामि अन्तिमपर्यन्तं सर्वे न पश्यन्ति, ये केपि अन्तिमपर्यन्तं पश्यन्ति कृपया उत्तराणि लिखन्तु एव। अनौपचारिकं श्रवणं किं नाम, अनौपचारिकश्रवणस्य को अर्थः भवति। अनौपचारिकश्रवणस्य अर्थं भवति विषय अतिरिक्तं परन्तु पाठ्यसम्पर्के। यः विषयः इत्युक्ते अनौपचारिक इत्युक्ते विषयात् अतिरिक्तं भवति किन्तु पाठ्यसम्पर्के भवति एव। परवर्ती प्रश्नं पश्यन्तु, किं चयनात्मकश्रवणस्य अन्तर्गतं भवति। चयनात्मकश्रवणस्य के सन्ति प्रारम्भिकसमये भवन्तः जानन्तु। चयनात्मकश्रवणे अस्ति समस्यामूलकं, नूतनशब्दग्रहणं, संरचनात्मक व्याकरणं, पुनश्च सन्दर्भगत। एतेषु प्रश्नः अस्ति चयनात्मकश्रवणस्य अन्तर्गतः कः भवति। अतः अत्र समीचीनम् उत्तरं भवति नूतनशब्दग्रहणम् इति। परवर्ती प्रश्नं पश्यन्तु, एकं विषयं वारं वारं श्रवणम् इत्युक्ते किम्। यदि एकं विषयं भवन्तः वारं वारं शृण्वन्ति तद् किं भवति, पर्याप्तश्रवणं भवति। एकाग्रश्रवणं श्रवणस्य अन्तर्भुक्तः। एकाग्रश्रवणः कस्य श्रवणस्य अन्तर्भुक्तः, एकाग्रश्रवणः सामान्यश्रवणस्य एव अन्तर्भुक्तः। यतोहि सामान्यश्रवणस्य एव अन्तर्भुक्तः भवति अस्माकं पर्याप्तश्रवणः, पुनश्च शान्तचित्तश्रवणः, इतोपि अनौपचारिकश्रवणः। अग्रे पश्यन्तु, विषयबहिर्भूत किन्तु पाठ्यसम्बन्धीय एतादृशश्रवणम् इति उच्यते अस्माकम् अनौपचारिकश्रवणम् इति।
अग्रे पश्यामः शिशुगीतानि अभिनयगीतानि द्वारा हास्यवीरकथा च शिक्षकः कक्षासु पाठयति। एतस्य मुख्यं लक्ष्यं किम् अस्ति एव, अथवा एतद् मुख्यं लक्ष्यं नास्ति, एतद् कस्मिन् स्तरे शिक्षकः पाठयति, उच्चमाध्यमिकस्तरे, प्राथमिकस्तरे, बाल्यात् एव किमपि न। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं भवति प्राथमिकस्तरे एव शिशुगीतानि अभिनयगीतानि हास्यवीरकथा च चलति। मित्राणि, एतदेव आसीत् अद्यतनसत्रं, यत्र वयम् एतेषु विषयेषु चर्चां कृतवन्तः। आशा करोमि भवन्तः अपि सकुशलम् एतत् सत्रे भागं गृहीतवन्तः। पुनः मिलामः आगामि सत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि।